गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव। कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु। नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च अशनं वसनं चैव ताम्बूलं तत्र कल्पय। गच्छ गौतम शीघ्रत्वं ग्रामेषु नगरेषु च।